नीलमणिरस्या रणकिङ्किणिमेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगति कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी बह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचनी संहृता शेषपाषण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्तसमाह्लादवचन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलरीभूतब्रह्माद्यानन्दसन्ततिः परा प्रत्यक्षितिरूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहो यागक्रमाराध्या रहस्तर्पणतर्पिता सद्यप्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवता युक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्थशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयना कुमुदाह्लादकौमुदी भक्तहार्दतमोभेदा भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवा परा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीममहिमा नित्ययौवनामदशालिनी मदघार्मितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमाततत्परसेविता कुमारगणनाधाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचनवासिनी सुमुखी नलिनी शुभ्रू शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसानप्रिया त्वत्था पशुलोकभयङ्करी अमृतादिमहाशक्तिसमृता ढाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंशोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशत्रोघवृथा स्निग्धौदनप्रिया महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामर्यादिविरावृता रक्तवर्णा। गुणनिष्ठा गुणार्णप्रीतमानसा। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। स्वाधिष्ठानां जगता चतुर्वक्त्रमनोहरा। शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्भिता। मेदोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता। दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता। अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता। हरिद्राणैकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। सर्वायुधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधामतिर्नेता श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्ति पुण्यलब्धा पुण्यश्रवणकीर्तना। पुलोमजार्चिता बन्धमोचनी बन्धुरालका। विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायिनी कालहन्ती कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तिनिधिर्नियन्ती निखिलेश्वरी। मैत्र्यादिवासनालभ्या महाप्रणयसाक्षिणी। पराशक्ति परानिष्ठा प्रज्ञानघनरूपिणी। माध्वीपालामसामत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता। महानीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करीभूता कमलाकोटिसेविता। शिरस्थिता चन्द्रनिभा पालस्थेन्द्रधनुप्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। प्रतिपन्मुखरा कान्तातिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। किङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी। ज्ञानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्रार्चिता लीला क्लुप्तब्रह्माण्डमण्डला। अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता। योगिनी योगदा योग्या योगानन्दायुगन्धरा। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी। एकाकिनी भूमरूपा द्वैताद्वैतवर्जिता। अन्नदा वसुधा बुद्धा ब्रह्मात्मैक्यस्वरूपिणी। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावाभावविवर्जिता। सुलभागतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजकृपा राजपीठनिवेशितनिजाश्रिता। राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। गुणोत्तीर्णा भगाराध्या मया भगवती मही। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रीशी दक्षिणामूर्तिरूपिणी। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। चित्कणानन्दकलिका प्रेमरूपा प्रियङ्करी। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। भवदावसुधा वृष्टिः पापारण्यदवानला। दौर्भाग्यतूलबातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेटिघनाघना। रोगपर्वतगम्भोणिर्मत्सुधारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डासुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गधात्री शुभगात्यम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुरादर्शा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दारकुसुमप्रिया। वीराराध्या विराट्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैरवाराध्या मन्त्रिणी न्यस्तराज्यदूः। त्रिपुरेशी जयत्तेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामदुःकामरूपिणी। कलानिधि काव्यकला रसज्ञा रससेवरिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परं ज्योतिः परं धाम परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्तविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्मणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसरित्री प्रचण्डज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी। जन्म मृत्युजरा तप्तजनविश्रान्तिदायिनी। सर्वोपनिषदुत्कृष्टा सान्त्यातीतकलात्मिका। गम्भीरा गगनार्थस्था गर्भिता गानलोलुपा। कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा। कार्यकारणनिर्मुक्ता कामकेली तरङ्गिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। त्रया त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा रामसुधा श्रुतिः। संसारपङ्कनिर्मग्नसमुद्धरणपण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्यविवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। वीरगोष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी। सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्निवारिणी। स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। चैतन्याभ्यसमाराध्या चैतन्यकुसुमप्रिया। सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा। कौलिनी केवलानर्घा कैवल्यपददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुमप्रख्या बाला लीला विनोदिनी। सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी। सुवासिन्यर्चनप्रीता शोभना शुद्धमानसा। बिन्दुदर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी। अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घशासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे हयग्रीवागस्त्यसंवादे।